चिप्लुण्कर् महानसे हार्दं स्वागतम्। अद्य वयं कारवेल्लव्यञ्जनं कथं निर्मातुं शक्यमिति पश्यामः। आदौ कारवेल्लं समीचीनतया प्रक्षाल्य लघुखण्डशः कर्तनं कृत्वा एकत्र स्थापनीयम्। इदानीं मिश्रकपात्रे सर्षपान्, आघर्षितं नारिकेलं, रक्तमरीचिकाश्च संयोज्य जलेन विना परुषतया चूर्णनं करणीयम्। अधुना एकस्मिन् भ्राष्ट्रे तैलं, चणकदलानि, माषदलानि, सर्षपाञ्च संयोज्य किञ्चित् भर्जनं कृत्वा अत्रैव कृष्णनिम्बपर्णानि अपि योजयित्वा पुनः भर्जनं कुर्मः। सर्षपाः स्फुटन्तः सन्ति, भर्जनं पर्याप्तम्। इदानीमत्र चूर्णीकृतनारिकेलमिश्रणं योजयित्वा अनुपस्कृतगन्धपरिमार्जनं यावत् भर्जनं कुर्मः। निमेषद्वयं यावत् भर्जनं कृतवती अस्मि, पर्याप्तम्। इदानीं मिश्रणमिदं एकस्यां स्थालिकायां स्थापयामः। अधुना अस्मिन्नेव भ्राष्ट्रे तैलं संस्थाप्य अत्र कारवेलखण्डाः योजनीयाः। पञ्चनिमेषान् यावत् कारवेलखण्डाः भर्जनीयाः। आयुर्वेदशास्त्रे कारवेलस्य गुणाः एवं प्रकारेण उक्ताः सन्ति। कारवेलं सकटुकं दीपनं कफपित्तजित, तिक्तं रुच्यं ज्वरश्वासकासगुल्महरं लघु। एवं कारवेलं कटु जीर्णक्रियादीपकं, कफपित्तनाशकं, तिक्तं रुचिकारकं, ज्वरनाशकं, श्वासरोगनाशकं, कासरोगनाशकं, गुल्मरोगनाशकं लघु च भवतीति आयुर्वेदे प्रोक्तम्। पञ्चनिमेषाः व्यतीताः, कारवेलखण्डाः अर्धं पक्वाः। इदानीमत्र हरिद्राचूर्णं, लवणं, तिन्त्रिण्याः रसं, गुडं च योजयित्वा सम्यक् मिश्रणं कृत्वा मिश्रणमिदं यावत् घनरूपं प्राप्नोति तावत्पर्यन्तं क्वाथयामः। प्रायः दशनिमेषाः अपेक्षन्ते। दशनिमेषाः व्यतीताः, अधुना मिश्रणं घनरूपे दृश्यते। इदानीमत्र भर्जितं नारिकेलमिश्रणं योजयामः। सम्यक् मिश्रणं कुर्मः। इदानीं स्वादिष्टं आरोग्यप्रदञ्च कारवेल्लव्यञ्जनम् ओदनेन सह भोक्तुं सज्जमस्ति। इदं व्यञ्जनं भवन्तः अपि निर्मान्तु। धन्यवादाः। पुनर्मिलामः।